श्रीगुरुभ्यो नमः श्री परमगुरुभ्यो नमः श्री परात्परगुरुभ्यो नमः श्री परमेष्ठिगुरुभ्यो नमः श्री सोशाखागुरुभ्यो नमः श्री कर्मशाखागुरुभ्यो नमः सर्वेभ्यो गुरुभर्गेभ्यो नमो नमः वन्देऽहं मङ्गलात्मानं भासद्वन्देत विग्रहं याज्ञवैक्यं मुनिश्रेष्ठं कृष्णं हरिहरप्रभः जितेन्द्रियं जितक्रोधस्तदाध्यानपरायणम् आनन्दं निलयं वन्दे योगानन्दमुनिस्परं वेदान्तवेद्यं सकलादवैद्यं दया सुधासिन्धुरनन्तरूपं श्रीराजवैद्यं परिपूर्णचन्द्रं श्रीमद्गुरोनित्यमहं नमामि वरदाथ सरस्वती रविशुक्रो बृहस्पति पञ्चैतानि स्मरं नित्यो वेदवारि प्रवर्तते वन्दे श्री शारदां देवी विष्णाधि पञ्चदेवतः गुरुं च रामचन्द्रं च वासुदेवाविधानकं वेदस्य शिवो वेदो वेदध्यायि सदाशिव तस्मादित्यप्रयुक्तेन वेद एव सदा पठेत् हरिः ओं गणानां त्वा गणपतिग्नो हवामहे प्रियाणां त्वा प्रियपतिग्नो हवामहे निधीनां त्वा निधीपतिग्नो हवामहे वसो मम श्रीमन्महासरस्वत्यै नमः।